विवेकानन्दस्य वीरवाणी इति पुस्तकस्य प्रस्तावनातः किञ्चित् स्वामीविवेकानन्दः परमसंस्कृतप्रेमी आसीत् सः सदैव स्वशिष्यान् संस्कृताध्ययनाय प्रेरयति स्म तान् पाठयति स्म च तस्य इह जीवनयात्रायाः अन्तिमदिने अपराह्ने स्वशिष्यान् लघुसिद्धान्तकौमुदीग्रन्थं पाठितवान् पश्चात् सायं पादक्रमाय गत्वा आगत्य सन्ध्याम् अनुतिष्ठन् ध्यानं कुर्वन् ब्रह्मैक्यः जातः एवं तस्य जीवनस्य अन्तिमदिने कृतम् अन्तिमं कार्यं नाम संस्कृतपाठनम् तस्य तत् कार्यम् अस्माभिः अग्रे नेतव्यं स्वामीविवेकानन्दस्य सर्वे संस्कृतं पठेयुः इति यः स्वप्नः आसीत् तं साकारीकर्तुम् अस्माभिः सर्वैः मनोयोगेन कार्यं करणीयं समयदानं धनदानं जीवनदानं च करणीयम् उत्तिष्ठत प्रचाराय, परिश्राम्यत <laughs>